भवानि पदं भवगम्यं कलातीत कल्याण कल्पान्तकारी सदा सच्चिदानन्द दाता पुरारी चिदानंद संदोहा मोहापहारी प्रसीद प्रसीद प्रभो मन्मथारी। नयावद उमानाथ पादारविन्दं भजन्ति हलोके परिवानराणां न तावत् सुखं शान्ति सन्तापनाशं प्रसीद प्रभो सर्वभूताधिवासं। न जानामि योगं जपं नैव पूजां न तोऽहं सदा सर्वदा शम्भुतोभ्यं जरा जन्म दुःख गताताप्यमानं प्रभो पाहि आपं नमामि शशाम्भो। रुद्राष्टकमिदं प्रोक्तं विप्रेण हरितोष्टये ये पठन्ति नरा भक्त्या तेषां शम्भो प्रसीदति। अंगं हरे पुलकभो सनमाश्रयन्तिं भृङ्गाङ्गनेव मुकुला वरणं तमालम् अङ्गे कृताखिल विभो तिरपाङ्गलीला माङ्गल्यदास्तु मम माङ्गलदेवताया मुग्धार्मुहुर्विदधते वदने मुरारी प्रेमात्र प्रणिहितानि गता गतानि मालादृशो मधुकरी भमहोत्पलीया सा मे श्रियं दिशतु सागर संभवाया विश्वामरेन्द्र पदवे भ्रमदान दक्षम् आनंद हे तुरधिका मुरवेद्विशोभि ईशं निषीदतु मयि क्षणमे क्षणार्धं मेन्देवरो दरसहो धर्मेन्दिराया आमेलिताक्षमधिगा न्यमुदा मुकुन्दम् आनन्दकन्दमणिमे समनङ्गतन्त्रम् आगे करस्थितितने निकपक्ष्मनेत्रं भोक्तये भवेत् मम भुजङ्गशयाङ्गनाया भावान्तरे मधुदिता श्रितकौस्तुभेया हारावलेव हरिनीलमयी विभाति कामप्रदा भगवतो विकटाक्षमालां कल्याणमावतु मे कमलालयाया कालाम्बुदा लीललितो रसिकैटभारी धारा धरे स्फुरतिया तदिराङ्गनेव। माधो समस्त जगतां महनीय मूर्तिं भद्राणि मे दिशतु भार्गवनन्दनाय प्राप्तं पदं प्रथमता किल यत् प्रभावान् माङ्गल्यभादिमधुमातिनि मन्मथेन मय्या भवेदधियमा तड़मे क्षणार्धं मन्दालसं चमकरालय कन्यकाया दद्यादया नुपवनो द्रविणाम्बुधारा मस्मिन् किञ्चन विहङ्गशिशौ विषण्णे दुष्कर्म धर्ममपनी यचिराय दूरम् नारायण प्रणयने नयनाम्बुवा इष्टाभिषेष्टमतयो पियया दयाद्र दृष्ट्वा त्रिवेष्टपदं सुलभं लभन्ते दृष्टे प्रहेष्टकमलो दरदेतिरेष्टा पोष्टं कृष्टमम पोष्करवेष्टरायः गिर्देवतेति गरुडा ध्वजसौन्दरेति शाकम्भरे शशिशेखरवल्लभेति श्रेष्ठे स्थिते प्रलयके लेशो संस्थितायै तस्यै नमस्त्रिभुवनैकगुरोस्तरुण्यै श्रोत्यै नमोऽस्तु शुभकर्मफलप्रसूत्यै रत्यै नमोऽस्तु रमणीयगुणार्णवायै शक्त्यै नमोऽस्तु सतपत्रनिकेतनायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै नमोऽस्तु नालिकनिभाननायै नमोऽस्तु दुग्धो दधिजन्मभूत्यै नमोऽस्तु सोमामृतसोदरायै नमोऽस्तु नारायणवल्लभायै सम्पत्कराणि सकले द्रियनन्दनानि साम्राज्यदा न विभवानि सरोरुहाक्षि त्वद्वन्दनानि दुरिता हरणोद्यतानि मामेव मातरनि सङ्कलयन्तु माने यत् कटाक्ष समुपासना विधि सेवकस्य सकलार्थ सम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारिहृदयेश्वरीं भजे। सरसिजनिलये सरोजहस्ते धवलतमांसुगन्धमाल्यशोभे भगवते हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं। दिग्धस्ते कनककुम्भमुखावसित सर्वाहिनी विमलचारुजलप्लुताङ्गी। प्रातर्नमामि जगतां जननीमशेष लोकाधिनाथ गृहिणीममृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणाप्रसङ्गैरपाङ्गैः अवलोकय मां किञ्चनानां प्रथमं पात्रं कृतिमिं दयाया। स्तुवन्ति ये स्तुते भूरिभिरन्नमहं त्रयीमयं त्रिभुवनमातरं दनाम गुणाधिका गुरुतरभाग्यभागिनो भवन्तु ते भुविताश्रया। मः पार्वती पतये हर हर महादेव। शिव शंभो भोले भोले भोले। शिव शंभो शिव शंभो शिव शंभो शिव शंभो शिव शंभो। मा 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 पार्वती पतये हर हर महादेव। मा सर्विताताय जगदाधारी त्वयि साष्टाङ्गं प्रणमस्तु प्रयत्नेन मया कृतः अन्यतां शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्षस्व शिवशंकर रक्षस्व परमेश्वर रक्षस्व परमेश्वरी। मः पार्वती पतये हर हर।